गुरुर्ब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वर गुरुस्साक्षात्परं ब्रह्म तस्मै श्रीगुरवे गजाननं भूतगणादिसेविदं कवित्थजं सारभक्षितं, पुमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्गजं सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सुरासुरे सेविदपादपङ्गज करिष्यराचित राचितगमनीयपुस्तक या यामं रत्नकिरीडकुण्डलधरं केयूरहारन्वितं सीतालङ्कृतवामभागममलम् सिंहास्थनस्थं प्रभुम् सुग्रीवादिसमस्तवानरकनैः संसेव्यमानं सदा विश्वामित्रपराशरादिमुनिभिः संस्तोयमानं भजे रामाय रामभद्राय रामचन्द्राय वेधस्य रघुनाधाय नाधाय सीताय पतये नमः आर्तारार्तिहन्तारां भीतानां भीदिनाशनं द्विषतां कालदण्डम् श्रीरामचन्द्रं नमाम्यहम् अग्रदपृष्ठदश्चैव पार्श्वयोश्च महाबलौ आगर्णपूर्णधन्वानौ रक्षतो रामलक्ष्मणो पूजन्दं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविदाशाखां वन्दे वाग्मीकिकोकिलं सानन्दरूपं सकलः आनन्दधारामृतपारिजातम् मानुष्यपत्मेषु जगत्स्वरूपं प्रणम्य तुञ्जत्तेरुत्तच्छनाचार्यपादम् राम एव परं ब्रह्म राम एव परं तपः राम एव परतत्त्वं श्रीरामो ब्रह्मतारकम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृदामस्तकाञ्जलिं मस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमतराक्षसान्दगं हरे राम हरे राम राम राम, राम, राम हरे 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 कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे